प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासु स्मारे नित्यमायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं वित्तमेव च सप्तमं विज्ञराजं च धूम्रवर्णं तदाष्टमं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यम्यहं पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यादिलब्धे विद्यां धनादिलब्धे धनं पुत्रादिलब्धे पुत्रान् मोक्षादिलब्धे गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादः।